नमस्ते प्रिय प्रेक्षकः। अत्र श्रीमदा वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः ध्यानयोगमिति षष्ठतमाध्यायात् समुद्धृतः 40तमः श्लोकः अहमत्र पठामि। श्रीभगवान् उवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। अतः श्लोकस्य पदच्छेदः पार्थ न एव इह न अमुत्र विनाशः तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। अनन्तरम् अन्वयः श्रीभगवान् उवाच पार्थ तस्य इह विनाशः न विद्यते एव अमुत्र न तात हि कल्याणकृत् कश्चित् दुर्गतिं न गच्छति। अन्ते सारांशश्च योगसिद्ध्यर्थं पुण्यकर्माणि अनुष्ठीय अपि विफलः योगभ्रष्टः पुण्यलोकाः प्राप्य चिरलोकम् उषित्वा अन्ते सदाचारतल्पराणां भवनेषु जन्म लभते इति श्लोकस्य आशयः। धन्यवादः।